ओम श्री महागणाधिपतये नमः। श्री गुरुभ्यो नमः। श्री मात्रे नमः। श्री वेंकटेश अष्टकम् पिलिचिन वेंटने पलिके दैवं श्री वेंकटेश्वरुडु। भक्तितो ई श्री वेंकटेश्वर अष्टकान्नि पठिस्ते लेदा विन्ना कूडा कोरिक एदैना सरे तप्पक तीरुतुंदि। पापालन्नी तोलगिपोतायि। पुत्र संतानं कलुगुतुंदि। संपद लभिस्तुंदि। जीवितंलो देनिकि भयं उंडदु अनि पेद्दलु चेप्तुन्नारु। శుభమస్తు. మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి. నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను. వాటిని విని భగవంతుని కృపకు పాత్రలు కండి. వివిధ రకాల ప్రయోజనాలను పొందండి. థ్యాంక్ యూ. శ్రీ వెంకటేశ్వర అష్టకం. వెంకటేశో వాసుదేవ ప్రద్యుమ్ నోమిత విక్రమ संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्ष सर्वदेवस्तुतो हरिः श्री नृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयदृग्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवासः श्रीनिवासश्रियपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णुरमिततेजसः त्रिकालेय पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसंकटे भूतसर्प पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत्प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं ऋणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशाष्टकम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोस्तुते। सर्वं श्रीकृष्णार्पणमस्तु।